ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्तां अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु शयितेष्वसुरेश्वरः ततः कोपपराधीन चेता शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्या षडशीतिरुधायुधाः कम्बूनां चतुरशीतिः निर्यान्तु स्वबलैर्वृताः कोटिवीर्याणि 50 असुराणां कुलानि वै 100 कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालकादौर्हृदा मौर्या कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तो आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासन निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् जास्वनैः पूरयामास धरणी गगनान्तरम् ततः सिंहो महानादम् अतीव कृतवान् नृप घण्टास्वनेन तन्नादम् अम्बिका चोपबृंहयत् धनुर्जा सिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना तं निनादमुपश्रुत्य दैत्यसैन्यैश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषां भवायामरसिंहानाम् अतिवीर्यबलान्विताः ब्रह्मेश गुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिः असुरान्योद्धुमाययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलो आयाता ब्रह्मणः शक्तिः ब्रह्माणी साभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्यान् अम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिः गरुडोपरि संस्थिता
शङ्खचक्रगदाशार्ङ्ग खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलम् रूपं या विभ्रतो हरे शक्तिः साप्याययौ तत्र वाराहीं बिभ्रति तनुं नारसिंहि नृसिंहस्य बिभ्रते सदृशं वपो प्राप्ता तत्र सटाक्षेप क्षिप्तनक्षत्रसंहते वज्रहस्ता तथैवैन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिः ईशानो देवशक्तिभिः हन्यतामसुराः शीघ्रं मम प्रीत्याह चण्डिकाम् ततो देवी शरीरात्तो विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा चाह धूम्रजटिलम् ईशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभताम् देवाः सन्तो हविर्भुजा योऽयं प्रयात पातालं यदि जीवितुमिच्छत बलावले पादथ चेत् भवन्तो युद्धकाङ्क्षिणा तदा गच्छत तृप्यन्तो मच्छिवाः पिशिते नवः यतो नियुक्तो दैत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिन् ततः सा ख्यातिमागता तेऽपि श्रुत्वा वचो देव्याः सर्वाख्यातं महासुराः अमरशापूरिता जग्मुः यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशक्त्यष्टिवृष्टिभिः ववर्षुरुद्धतामर्षाः तां देवीममरारय सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वधान् चिच्छेदलीलयाद्माता धनुर्मुक्तैर्महेषुभिः तस्याग्रतस्तथा काली शूलपातविदारितान् खट्वाङ्गपोथितांश्चारीन् कुर्वती व्यचरत्तदा कमण्डलुजलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणी चाकरोच्छत्रून् येन स्मधावते माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जघान कौमारी तथा शक्त्यातिकोपना ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः पृथिव्यां रुधिरोगप्रवर्षिणा तुण्डप्रहारविध्वस्ता दंष्ट्राग्रशतवक्षसः वाराहमूर्त्यान्यपतं चक्रेण च विदारिता नखैर्विदारितांश्चान्यान्
भक्षयन्ते मासुरान् नारसिंहि चचाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुराः शिवदूत्यभिदूषिताः पेतुः पृथिव्यां पतितां तांश्चखादात्थ सा तदा इति मातृगणं क्रुद्धं मर्दयन्तं मासुरान् दृष्ट्वाभ्युपायैर्विविधैः नेषुर्देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो मासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः युयुधे सगदा पाणिः इन्द्रशक्त्या मासुरः ततश्चैन्द्रे स्ववज्रेण रक्तबीजमताडयत् कुलिशेनाहतस्याशो बहुशुस्रावशोणितम् समुत्तस्तुस्ततो योधा तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जाताः तद्वीर्यबलविक्रमाः ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्र शस्त्रपातातिभीषणम् पुनश्च वज्रपातेन शतमस्य शिरो यदा ववाह रक्तं पुरुषाः ततो जाता सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रेत्तमसुरेश्वरम् वैष्णवे चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्मासुरैः शक्त्या जघानकौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं मासुरम् स चापि गदया दैत्यः सर्वा एवाहनत्पृथक् मातृकोपसमाविष्टो रक्तबीजो मासुरः तस्याहतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघः तेनासञ्चतशोऽसुराः तैश्चासुरास्रक्सम्भूतैः असुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजग्मुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दून्मासुरान् रक्तबिन्दो प्रतिच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ति चररणे तदुत्पन्नान् मासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यते भक्ष्यमाणा स्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी
शूलेनाभिजघान्तम मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वा जघानाथ गदया तत्र चण्डिकाम् न चास्या वेदना चक्रे गदापातोऽल्पिकामपि तस्याः तस्य देहात् बहुशुस्रावशोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीक्षते मुखे समुद्गता ये स्यात् रक्तपातान् महासुराः तांश्चखादाथ चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिभिरुष्टिभिः जघान रक्तबीजं तं चामुण्डापीतशोणितम् सपपात महीपृष्ठे शस्त्रसङ्घसमाहतः नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलम् अवापुस्त्रिदशा नृपा तेषां मातृगणो जातो ननर्ता सृङ्मदोद्धतः ओमिति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये रक्तबीजवधो नामाष्टमोऽध्यायः।